अध्याये चत्वारे चत्वारे भाषाशिक्षणस्य कौशलानि। कौशलानां प्रकाराः। भाषा कापि भवतु तस्याः अध्यापनाय सामान्योद्देश्यानि अवश्यं भवति। उद्देश्यं विना कोऽपि किमपि न करोति। भाषाध्ययनाय अध्यापनाय च उद्देश्यानि आवश्यकानि भवन्ति। सामान्योद्देश्यानि विशिष्टोद्देश्यानि द्विधा विभक्तानि सन्ति। संस्कृतभाषायाः अध्यापनाय अपेक्षिताः लक्षिताधिगमविशेषाः स्पष्टीकरणानि च अत्र विवेच्यन्ते। प्रायः छात्राणां कृते श्रवण भाषण लेखन पठनेति चतुर्विधेषु कौशलेषु दक्षतायाः सम्पादनमेव भाषायाः प्रधानानि उद्देश्यानि सन्ति। एतानि चत्वारि कौशलान्येव भाषायाः सामान्योद्देश्यानि सन्ति। एतैर्लिखिताधिगमविशेषैः भाषायामधिकारं सम्पाद्य तस्यां सम्यक्तया व्यवहर्तुं प्रयत्नः विधेयः अध्यापकेन। एवं चतुर्विधेषु कौशलेषु नैपुण्यसम्पादनं भाषायाः सांकेतिकं प्रयोजनं वर्तते। भाषा भावोद्वेगो प्रेरणा चमत्कारः सम्भाषणे नैपुण्यं जनयते। अनन्तरं साहित्यमुत्पादयते। ततः परं तथ्यं तेन हृदयनैर्मल्यं सिद्ध्यते। फलतः सर्जनात्मकशक्तिः समुत्पन्ना भवितुमर्हते। एवमुद्दीपनप्रयोजनसम्पादनमेव अध्यापकस्य कर्तव्यं वर्तते। प्रशिक्षणस्तरे विशिष्टभाषा अध्यापने शिक्षाशास्त्रिभिः इमे लक्षिताधिगम विशेषाः स्वीकृताः। ते यथा 1. ज्ञानात्मकलक्षिताधिगमविशेषाः 2. अवगाहनात्मकलक्षिताधिगमविशेषाः 3. अनुप्रयोगात्मकलक्षिताधिगमविशेषाः 4. विश्लेषणात्मकलक्षिताधिगमविशेषाः 5. संश्लेषणात्मकलक्षिताधिगमविशेषाः 6. मूल्याङ्कनात्मकलक्षिताधिगमविशेषाः। संस्कृतेऽपि इमे लक्षिताधिगमविशेषाः स्वीकृता एव। संस्कृतभाषायां विद्यमाना प्रधानलक्षिताधिगमविशेषाः तेषां स्पष्टीकरणानि च अत्र प्रस्तूयन्ते। चतुर्विध कौशलानि तानि यथा 1. श्रवणकौशलं 2. भाषणकौशलं 3. पठनकौशलं 4. लेखनकौशलम् इति। मूलतः विचारग्रहणं विचाराभिव्यक्तिरित्येतत् द्वयं कस्यापि भाषायाः शिक्षणस्य प्रधानमुद्देश्यं भवति। भाषितस्य श्रवणेन लिखितस्य वाचनेन विचारग्रहणं सिद्ध्यते। तथा भाषणेन लेखनेन च विचाराभिव्यक्तिः क्रियते। एवमेतेषां चतुर्णामुद्देश्यानां साधनाय विभिन्नाः क्रियाः भवन्ति। विभिन्नेषु स्तरेषु स्तरानुगुणमुद्देश्यानां विवेचनमत्र विचारितम्। 1. श्रवणकौशलम्। भाषायाः प्राथमिकं कौशलमिदम्। इदं कौशलमपि कश्चन लक्षिताधिगमविशेषः। भाषायाम् अयमेवाद्यः लक्षिताधिगमविशेषः। अधोलिखितानि स्पष्टीकरणानि आवश्यकानि सन्ति। श्रवणकौशलस्य साधनानि 1. गुरुमुखं 2. परिवारसदस्याः 3. आकाशवाणी 4. दूरवाणी 5. दूरदर्शनं 6. ध्वनिमुद्रणयन्त्रं 7. सङ्गणकयन्त्रं 8. ध्वनिविस्तारकयन्त्रम् इत्यादयः। वाचिकक्रियायाः वर्णरूपमेव लेखनं। ध्वनिरूपे विद्यमानं भाषांशं लिपिरूपे अवतारणमेव लेखनमित्युच्यते। वाग्रूपभाषायाः स्थिररूपप्रदानमेव लेखनम्। लेखनमाधृत्य तद्व्यक्तीनां जीवनपद्धतिं ज्ञातुं शक्नुमः। भाषायाः रूपद्वयमस्ति मौखिकं लिखितञ्चेति। वर्णात्मकशब्दे भावानामभिव्यक्तिः मौखिकं रूपं भवति। एतेषां वर्णानां रेखात्मकसङ्केतैः लिपिरूपेण निबन्धनं भाषायाः लिखितं रूपं भवति। मौखिकरूपं तात्कालिकं भवति। लिखितस्तु स्थायी भवति। मौखिकं तु प्रत्यक्षं विद्यमानान् जनानेव बोधयति। लिखितं तु देशान्तरे कालान्तरे च विद्यमानानपि जनान् बोधयति। अतः स्पष्टं सुन्दरं च अक्षराणां लेखनं भाषाध्ययनस्य प्रमुखमङ्गं भवति। 2. भाषणकौशलम्। इदं कौशलं छात्राणां द्वितीयो लक्षिताधिगमविशेषः। वाग्रूपं भावप्रकटनमेव भाषणं। परिसरप्रभावेण आधारेण वा भाषणशक्तिः जायते वर्धते च। यतो हि श्रवणकौशलानन्तरमस्य कौशलस्य प्राधान्यमस्ति। एतत् सम्पादयितुम् अधोलिखितानि स्पष्टीकरणानि सामान्योद्देश्यानि वा आश्रयणीयानि सन्ति। इदं कौशलं छात्राणां द्वितीयो लक्षिताधिगमविशेषः। वाग्रूपं भावप्रकटनमेव भाषणं। परिसरप्रभावेण आधारेण वा भाषणशक्तिः जायते वर्धते च। यतो हि श्रवणकौशलानन्तरमस्य कौशलस्य प्राधान्यमस्ति। एतत् सम्पादयितुम् अधोलिखितानि स्पष्टीकरणानि सामान्योद्देश्यानि वा आश्रयणीयानि सन्ति। भाषणकौशलोद्देश्यानि हि 1. अचां हलाञ्च स्पष्टतया भाषणं। 2. अल्पप्राण महाप्राणयोः भेदं प्रदर्श्य भाषणं। 3. वबननशपस इत्यादीनामुच्चारणे तारतम्यत्वं यथा जानन्ति तथा भाषणं। 4. समवेगेन भाषणं स्यात्। 5. भाषणं सन्दर्भोचितं यथा स्यात् तथा सम्पादनम्। 6.
अवच्छिन्नं भाषणं यथा स्यात् तथा सम्पादनम्। 7 गद्यपद्ययोः गत्यनुगुणं भाषणम्। 8 विना सभाकम्पं सधैर्य भाषयितुम् अवकाशप्रकल्पनम्। 9 रसानुगुणं भाषणे आरोहावरोहक्रमसम्पादनम्। 1 भावानुगुणं समुचितभाषायाः उपयोजनम्। 1 पर्याप्तकण्ठस्वरेण भाषणसम्पादनम्। 1 आदिमध्यान्तारनुगुणं भाषणकौशलसम्पादनम्। 1 श्रोतॄणां यथा भाव आगतो भवति तथा भाषणदाने प्रेरणादानम्। 1 विरामार्धविराम अनुगुणं भाषणम्। 1 विभिन्नभाषाभाषिणः विदुषां सर्वे भावावगाहने यथा दक्षा भवेयुः तथा भाषितुम् अवकाशप्रकल्पनम्। उपर्युक्तानि उद्देश्यानि परिपाल्य यः भाषणं करोति सः न केवलं श्रोताकर्षकभाषणे अपितु पठनकौशले अपि दक्षो भवेत्। वाचनं लिखिताक्षराणां भाषणरूपं भवति। अतः भाषणकौशलं विना भाषाज्ञानम् अपरिपक्वम् अपूर्णञ्च भवति। अर्थपूर्वकमुच्चारणमपि भाषणकौशलस्य विशिष्टता वर्तते। 3 पठनकौशलम्। संस्कृताध्यापकेन दृष्टौ स्थापनीयम् अन्यत् कौशलमस्ति पठनमिति। पठ व्यक्तायां वाच्य इत्यस्मात् धातोः निष्पन्नस्य पठन इति शब्दस्य अर्थग्रहणपूर्वकं स्पष्टरूपं वाचनम् इत्यर्थः। लौकिकानां हि साधूनामर्थं वागनुवर्तते। ऋषीणां पुनराद्यानाम्। उत्तररामचरिते कथित श्लोकेन ज्ञायते यत् पठने प्रथमं शब्द तस्मात् अर्थः अन्विष्यो भवति। छात्राः श्रवणापेक्षया पठनेन अधिकं ज्ञानं समुपार्जयन्ते। सस्वरं पठनं मौनपठनं चेति द्विविधं पठनकौशलम्। सस्वरवाचने स्वरयन्त्रस्य मुखस्य उपयोगात् परिश्रमः अधिको भवति। मौनवाचनस्याभ्यासः छात्राणामत्यन्तमावश्यकम्। तेन च निष्प्रयासं दीर्घकालं विस्तृतवाचनं कर्तुं शक्यते। किञ्च अल्पेन कालेन बहु अध्येतुं शक्यते। सस्वरवाचनं सर्वथा अर्थज्ञानपूर्वकं स्यात्। प्रारम्भिकस्तरे शुद्धवाचनस्य महत्त्वमधिकं भवति। मौखिकभावाभिव्यक्तेः साधनत्वेन वाचनस्य मूल्यं भवति। सभायां भाषणस्याभ्यासः सस्वरवाचनद्वारा प्राप्तुं शक्यते। सस्वरवाचनस्य समुचिताभ्यासान्तरमेव छात्राः मौनवाचनाय प्रेरणीयाः। प्रारम्भिकदशायाम् अध्यापित पाठभागस्य मौनवाचनाय अर्थग्रहणाय च छात्राः आदेष्टव्याः। 4 लेखनकौशलम्। वाचिकक्रियायाः वर्णरूपमेव लेखनम्। ध्वनिरूपे विद्यमानं भाषांशं लिपिरूपे अवतारणमेव लेखनमित्युच्यते। वाग्रूपभाषायाः स्थिररूपप्रदानमेव लेखनम्। लेखनमाधृत्य तद्व्यक्तीनां जीवनपद्धतिं ज्ञातुं शक्नुमः। भाषायाः रूपद्वयमस्ति मौखिकं लिखितञ्चेति। वर्णात्मकशब्दे भावानामभिव्यक्तिः मौखिकं रूपं भवति। एतेषां वर्णानां रेखात्मकसङ्केतैः लिपिरूपेण निबन्धनं भाषायाः लिखितं रूपं भवति। मौखिकरूपं तात्कालिकं भवति। लिखितस्तु स्थायी भवति। मौखिकन्तु प्रत्यक्षं विद्यमानान् जनानेव बोधयति। लिखितन्तु देशान्तरे कालान्तरे च विद्यमानानपि जनान् बोधयति। अतः स्पष्टं सुन्दरञ्च अक्षराणां लेखनं भाषाध्ययनस्य प्रमुखमङ्ग भवति। ख श्रवणपठनयोः ग्रहणशीलता। अखिलभूमण्डले यत्र कुत्रापि निवसन्तः जनाः राजनेतारः शिक्षकाः वा शिक्षा इति शब्दस्य प्रयोगं कुर्वन्ति। कौशले कुशलता भवति। पठनशिक्षणक्षेत्रे तस्य शिक्षणस्य महत्त्वम् अधिकं वर्तते यस्य सम्पादनं विभिन्नकौशलैः क्रियते। एतैः कौशलैः शिक्षणस्य विकासः भवति। कौशलसम्पन्नाध्यापकः छात्रेषु कुशलताम् उत्पादयितुं समर्थो भवति। श्रवणस्य ग्रहणशीलता अधोलिखितानि सन्ति। यथा 1 अच्-हल् वर्णानां मध्ये भेदज्ञानम्। 2 आभ्यन्तरबाह्यप्रयत्नयोर्मध्ये भेदज्ञानम्। यथा वर्णानां मुखात् बहिः निष्क्रमणात् पूर्वमेव मुखे यः यत्नो भवति सो आभ्यन्तरः एवं च वर्णानां मुखात् वर्णनिष्क्रमणसमये यः यत्नो भवति सः बाह्यः। 3 अल्पप्राण महाप्राणयोर्मध्ये भेदस्पष्टीकरणम्। 4 ऋ वर्णयोः विलक्षण उच्चारणानुस्मरणम्। 5 पंचषु वर्गेषु विद्यमानानाम् अनुनासिकाननुनासिकवर्णानाम् उच्चारणभेदज्ञानप्रदर्शनम्। 6 श-प-स-ज्ञ इति वर्णानामुच्चारणे ध्वनिभेदानुस्मरणम्। 7 क्ष-क्ष-ष्ट-श-च सदृशसंयुक्ताक्षराणामुच्चारणे ध्वनिभेदस्मरणम्। 8 गद्यपद्ययोः पठने भेदज्ञापनम्। 9 विरामार्धविरामयोः भेदश्रावणम्। 10 प्रकटनम् आज्ञाप्रश्न आश्चर्यार्थकसूचकवाक्यान्तेषु विद्यमानानां ध्वनिभेदानां श्रावणम्। 1 विविधभाषाप्रभावेण व्यवह्रियमाणानां वर्णभेदश्रावणम्। 1-2 उदात्तानुदात्तस्वरित भेदज्ञापनम्। 1-3 ह्रस्व-दीर्घप्लुत भेदश्रावणम्। 1-4 जिह्वामूलीयोपद्मानीययोः भेदज्ञापनम्। 1-5
श्रवणकौशलवर्धनाय प्रथमिकस्तरे शिशुगीतानि, अभिनयगीतानि, हास्यवीर अद्भुत रसात्मकाः कथाश्च श्रावणीयानि। माध्यमिकस्तरे करुणवीरहास्यरसोपेताः कथाः श्रावयितुं शक्नोते शिक्षकः। उच्चस्तरे नवरसोपेतानां गीतानां, कथानां, श्लोकानां च श्रवणं कारणीयम्। भाषणसामर्थ्यसमुपार्जनाय श्रवणकौशलानि आवश्यकानि भवन्ति। एतानि श्रवणकौशलस्योद्देश्यानि सरलं शुद्धं च संस्कृतं वक्तुं समर्थाः भवेयुः छात्राः, एवं च सरले शुद्धे च संस्कृते स्वीयान् विचारान् लिखितुं प्रभवेयुः। पठनकौशलस्य ग्रहणशीलता अधोलिखितानि सन्ति, यथा 1. ध्वनिलिप्योः स्पष्टः सम्बन्धः यथा स्यात् तथा पठनम्। 2. अर्थावगाहनपूर्वकं पठनाय अवकाशप्रकल्पनम्। 3. कक्षोचितस्वरेण पठनम्। 4. अविच्छिन्नतया पठनम्। 5. विविधभाषागतचिह्नानि, उदात्तानुदात्तस्वरितानुगुणं पठनकौशलसम्पादनम्। 6. गद्यपद्ययोर्गतिमनुसृत्य पठनम्। 7. आङ्गिकाभिनयस्यापेक्षया वाचिकाभिनयस्य प्राधान्यं प्रदाय पठनम्। 8. व्याघ्री यथा हरेत् पुत्रान् दंष्ट्राभ्यां न च पीडयेत्, भीतापतनभेदाभ्यां तद्वद्वर्णान् प्रयोजयेत्। अर्थात् येन प्रकारेण पतनभेदाभ्यां भीता व्याघ्री सावधानतया स्वपुत्रान् दंष्ट्राभ्यां धृत्वान्यत्र नयति तथैव वर्णानामुच्चारणे जागरूकतया भाव्यम्। न च तत्र शैथिल्यं व्याघातं वा कुर्यात्। उच्चारितवर्णानां कृते सदैव सावधानो भवेत्। एतानि स्पष्टीकरणानि मनसि निधाय यः पठते सः पठनकौशले दक्षो भवेत्। एवं सः श्रोताकृष्टः भवेत्। पठन वाचन शिक्षणविधिः। वाचनशिक्षणे प्रधानतः त्रयो विधयः सन्तीति। ते च वर्णमालाविधिः। अस्मिन् विधौ वर्णमालायां येन क्रमेण वर्णाः पाठ्यन्ते स्वराः, व्यञ्जनानि च तेषां बोधनानन्तरं संयुक्ताक्षराणां, पदानां, वाक्यानां च शिक्षणं क्रमशः क्रियते। संस्कृतवर्णमाला वैज्ञानिकी भवति। अत्र स्वराः, व्यञ्जनानि च यथा लिख्यन्ते तथैव पठ्यन्ते। अतः वर्णमालाशिक्षणेन स्वरयन्त्रस्य नियमितं प्रशिक्षणं भवति। 2. शब्दशिक्षणविधिः। सार्थकशब्दानां शिक्षणं क्रियते। छात्रः प्रथमं शब्दान् एव उच्चरते। विदुषां विधिः। 3. वाक्यशिक्षणविधिः। अयं विधिः सर्वोत्तमः मनोवैज्ञानिकः स्यात्। भाषायां वाक्यमेव अर्थबोधिका अन्वितिर्भवति। शब्दाः वर्णाश्च तदटकाः भवन्ति। वैयाकरणाः अपि अखण्डवाक्यस्फोटमेव अर्थबोधकं मन्यन्ते। अतश्चायं विधिः छात्राणाम् आसक्तिकरो भवति। 4.